अवतार मेहर बाबा की जय। मातृश्री मेहर गायत्री देवी समेत सद्गुरु श्री मेहर चैतन्य जी महाराज की जय। ओम श्री गुरुभ्यो नमः। हरि ओम। ॐ तच्छं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शं नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद्विराड जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म इत्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या अऋषयश्च ये तस्माद्यज्ञाः सर्वहुतः सम्भृतं पृषदाज्यम् पशुगस्तागश्चक्रे वायव्यान् आरण्यां ग्राम्याश्च ये तस्माद्यज्ञाः सर्वहुतः अरुचः सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोह जज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः कथिता व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरुपादावुच्येते ब्राह्मणोऽस्य मुखमासीत्
बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा ॐ तच्छं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शं नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्तिः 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 हरिः ॐ तस्य श्रीमेहर्बाबार्पणमस्तु। मातृश्री मेहर गायत्री देवी समेत सद्गुरु श्री मेहर चैतन्य जी महाराज की जय। अवतार मेहर बाबा की जय। मातृश्री मेहर गायत्री देवी समेत सद्गुरु श्री मेहर चैतन्य जी महाराज की जय। ओम श्री गुरुभ्यो नमः। हरिः ओम।
हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषताम् कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसख कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नुद मे गृहात् गन्धद्वारान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीगं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनागं रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लीतवसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानहम् यस्सुचिः प्रयतो भूत्वा जुहियादाजमन्वहम् श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत् आनन्दः कर्दमश्चैव चिक्लीत इति विश्रुताः अर्षयस्ते त्रयः पुत्राः स्वयं श्रीदेवी देवता पद्मासने पद्म ऊरू पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अस्वदायी च गोदायी धनदायी महाधने धनं मे जुषतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्त्यस्वाजा विघोरतं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे
धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते विभावरिदिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विषो जहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधस्व या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौपासमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते हरिः ॐ तस्य श्रीमेहेर्बाबार्पणमस्तु मातृश्री मेहेर गायत्री देवी समेत सद्गुरु श्री मेहेर चैतन्य जी महाराज की जय। अवतार मेहेर बाबा की जय। मातृश्री मेहेर गायत्री देवी समेत सद्गुरु श्री मेहेर चैतन्य जी महाराज की जय। ओम श्री गुरुभ्यो नमः। हरिः ओम। कस्मिन्नङ्गे तपो अस्याधितिष्ठति कस्मिन्नङ्गे रतमस्याध्याहितं क्व व्रतं क्व श्रद्धास्य तिष्ठति कस्मिन्नङ्गे सत्यमस्य प्रतिष्ठितं कस्मादङ्गात् दीप्यते अग्निरस्य कस्मादङ्गात् पवते मातरिस्वा कस्मादङ्गाद्विमिमीतेऽधि चन्द्रमा महस्खम्भस्य मिमानो अङ्गं कस्मिन्नङ्गे तिष्ठति भूमिरस्य कस्मिन्नङ्गे तिष्ठत्यन्तरिक्षं कस्मिन्नङ्गे तिष्ठत्याहिताद्यौः कस्मिन्नङ्गे तिष्ठत्युत्तरं दिवः क्वाः प्रेप्सन्दीप्यत ऊर्ध्वो अग्निः
क्वाः प्रेप्सन् पवते मातरिस्वा यत्र प्रेप्सन्तीरभियन्त्यावृतः स्कम्भं तं ब्रूहि कथमस्वि देवसः। क्वा आर्धमासाः क्वयन्ति मासाः संवत्सरेण सह संविधानाः यत्र यन्त्रुतवो यत्रार्तवाः स्कम्भं तं ब्रूहि कथमस्वि देवसः। क्वाः प्रेप्सन्ति युवती विरूपे अहोरात्रे द्रवतः संविधाने यत्र प्रेप्सन्तीरभियन्त्यापः स्कम्भं तं ब्रूहि कथमस्वि देवसः। यस्मिन् स्वब्ध्वा प्रजापतिर्लोकान् सर्वा अधारयत् स्कम्भं तं ब्रूहि कथमस्वि देवसः। यत्परममवमं यच्च मध्यमं प्रजापतिः ससृजे विश्वरूपं कियता स्कम्भः प्रविवेश तत्र यन्न प्राविशत् कियत्तद्बभूव। कियता स्कम्भः प्रविवेश भूतं कियद्भविष्यदन्वासयेस्य एकं यदङ्गमकृणोत् सहस्रधा कियता स्कम्भः प्रविवेश तत्र यत्र लोकांश्च कोशांश्चापो ब्रह्मजना विदुः असच्च यत्र सच्चान्तः स्कम्भं तं ब्रूहि कथमस्वि देवसः। यत्र तपः पराक्रम्य व्रतं धारयत्युत्तरं रतं च यत्र श्रद्धा चापो ब्रह्म समाहिताः स्कम्भं तं ब्रूहि कथमस्वि देवसः। यस्मिन् भूमिरन्तरिक्षं द्यौर्यस्मिन्नध्याहिता यत्राग्निश्चन्द्रमाः सूर्यो वातस्तिष्ठन्त्यार्पिताः स्कम्भं तं ब्रूहि कथमस्वि देवसः। यस्य त्रयस्त्रिंशद्देवा अङ्गे सर्वे समाहिताः स्कम्भं तं ब्रूहि कथमस्वि देवसः। यत्र ऋषयः प्रथमचार्चः सामयजूर्महि एकशिर्यस्मिन्नार्पितः स्कम्भं तं ब्रूहि कथमस्वि देवसः। यत्रामृतं च मृत्युश्च पुरुषेधि समाहिते समुद्रो यस्य नाड्याः पुरुषेधि समाहिताः स्कम्भं तं ब्रूहि कथमस्वि देवसः। यस्य चतस्रः प्रदिशो नाड्याः तिष्ठन्ति प्रथमाः यज्ञो यत्र पराक्रान्तः स्कम्भं तं ब्रूहि कथमस्वि देवसः। ये पुरुषे ब्रह्मविदुस्ते विदुः परमेष्ठिनं यो वेद परमेष्ठिनं यश्च वेद प्रजापतिं ज्येष्ठं ये ब्राह्मणं विदुस्ते स्कम्भमनुसंविदुः यस्य शिरो वैश्वानरश्चक्षुरङ्गिरसो भवन् अङ्गानि यस्य यातवः स्कम्भं तं ब्रूहि कथमस्वि देवसः। यस्य ब्रह्ममुखमाहुर्जिह्वां मधुकसामुता विराजमूढो यस्याहुः स्कम्भं तं ब्रूहि कथमस्वि देवसः। यस्मादृचो अपातक्षन् यजुर्यस्मादपाकशन् सामानि यस्य लोमान्यदर्वान् गिर्यसो मुखं स्कम्भं तं ब्रूहि कथमस्वि देवसः। असच्छाखां प्रतिष्ठन्तीं परममिव जना विदुः उतो सन्मन्यन्ते वरे ये ते शाखामुपासते यत्रादित्याश्च रुद्राश्च वसवश्च समाहिताः भूतं च यत्र भव्यं च सर्वे लोकाः प्रतिष्ठिताः स्कम्भं तं ब्रूहि कथमस्वि देवसः।
यस्य त्रयस्त्रिंशद्देवा निधिं रक्षन्ति सर्वदा निधिं तमद्य को वेदयन् देवाभिरक्षता यत्र देवा ब्रह्मविदो ब्रह्मज्येष्ठमुपासते यो वैतान् विद्यात् प्रत्यक्षं सद्ब्रह्मा वेदिता स्यात् बृहन्तो नाम ते देवा ये सतः परिजज्ञिरे एकं तदङ्गं स्कम्भस्या सदाहु परो जनाः यत्र स्कम्भः प्रजनयन् पुराणं व्यवर्तयत् एकं तदङ्गं स्कम्भस्य पुराणमनुसंविदुः यस्य त्रयस्त्रिंशद्देवा अङ्गे गात्रा बिभेजिरे तान्वयत्रयस्त्रिंशद्देवानेके ब्रह्मविदो विदुः हिरण्यगर्भं परममनत्युद्यं जना विदुः स्कम्भस्तदग्रे प्रासिञ्चिद्धिरण्यं लोके अन्तरा स्कम्भे लोकाः स्कम्भे तपः स्कम्भे धृतमाहितं स्कम्भत्वा वेद प्रत्यक्षमिन्द्रे सर्वं समाहितम् इन्द्रे लोका इन्द्रे तपः इन्द्रे धृतमाहितम् इन्द्रं त्वा वेद प्रत्यक्षं स्कम्भे सर्वं प्रतिष्ठितं नाम नाम्ना जोहवीति पुरा सूर्यात् पुरोषसः यदचः प्रथमं सम्बभूव सः तत्स्वराज्यमियाय यस्मान्नान्यत् परमस्ति भूतं यस्य भूमिः प्रमान्तरिक्षमुतोदरं दिवं यश्चक्रे मूर्धानं तस्मै ज्येष्ठाय ब्रह्मणे नमः यस्य सूर्यश्चक्षुश्चन्द्रमाश्च पुनर्नवः अग्निं यश्चक्र आस्यां तस्मै ज्येष्ठाय ब्रह्मणे नमः यस्य वातः प्राणापानौ चक्षुरङ्गिरसो भवन् दिशो यश्चक्रे प्रज्ञानीस्तस्मै ज्येष्ठाय ब्रह्मणे नमः स्कम्भोदाधारद्या वा पृथिवी उभे इमे स्कम्भोदाधारोर्वान्तरिक्षं स्कम्भोदाधारप्रतिषषडर्वीः स्कम्भ इदं विश्वं भुवनमाविवेश यस्रमात्तपसो जातो लोकान् सर्वान् समानसे सोमं यश्चक्रे केवलं तस्मै ज्येष्ठाय ब्रह्मणे नमः कथं वातो नेलयति कथं न रमते मनः किमापः सत्यं प्रेप्सन्ति कदाचन महद्यक्षं भुवनस्य मध्ये तपसि क्रान्तं सलिलस्य पृष्ठे तस्मिन् चयन्ते यवुके च देवा वृक्षस्य स्कन्दः परित इव शाखाः यस्मै हस्ताभ्यां पादाभ्यां वाचा श्रोत्रेण चक्षुषा यस्मै देवाः सदा बलिं प्रयच्छन्ति विमिते मितं स्कम्भं तं ब्रूहि कथमस्मि देवसः अपतस्य हतं तमो व्यावृत्तः सपाप्मना सर्वाणि तस्मिन् ज्योतिंषियाणि त्रीणि प्रजापतौ यो वेतसं हिरण्ययं तिष्ठन्तं सलिले वेद स वै गुह्यः प्रजापतिः तन्त्रमे एके युवती विरूपे अभ्याक्रामं वयतः षण्मयूखम् प्राण्यातन्तूं स्थिरते धत्ते अन्यानापवृञ्जाते न गमातो अन्तं तयोरहं परिनृत्यन्त्योरिव न विजानामि यतरा परस्तात् पुमानेन द्वयत्युङ्गृणत्ति पुमानेन द्विजभाराधिनाके इमे मयूखावुपतस्तभुर्दिवं
सामानि चक्रुस्तसराणि वातवे। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तस्य श्री मेहर बाबार्पणमस्तु। अवतार मेहर बाबा की जय। मातृश्री मेहर गायत्री देवी समेत सद्गुरु श्री मेहर चैतन्य जी महाराज की जय।